यत्कान्तिं पङ्कजानां न हरति कुरुते प्रत्युदाधिक्यरम्यां नोधत्ते तारकाभां तिरयति नितरामासु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्यात् चक्षुः सामान्यचक्षुर्विसदृशमघभित् भास्वतस्तान्महो वः क्ष्मां क्षेपी यक्षपाम्बः शिशिरतरजलस्पर्शतर्षादृतेव द्रागासानेतुमासाद्विरदकरसरः पुष्कराणीव बोधम् प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि घृणये वातिवेगाद्दवीय स्युद्धामद्योतमाना दहतु दिनपते दुर्निमित्तं ज्युतिर्वः नो कल्पापायवायोरदयदयदलक्ष्माधरस्यापि गम्या गाढोद्गीर्णज्ज्वलश्रीरहनिनरहिता नोतमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गान्न पुनरुपगता मोषमुष्टत्विषो पत्तिः सैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः निःशेषा सेवपूरप्रवरगुणश्लेघनीयस्वरूपा पर्याप्तं नो दयादो दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तं ज्ञानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुं भग्नस्येद्दारुचिर्वो रुचिरिव रुचितस्ताप्ये स्यात्तये वस्तुनोऽस्तु बिभ्राणाशक्तिमासु प्रशमितबलवत्तारकौचिज्यपूर्वीं कुर्वाणो लीलया तस्सिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिसेनीम् आवहन् वीक्षणानां बालो लक्ष्मीमपारामपरयिव भोः अहर्पते रातपो वः ज्योत्स्नां साकर्षपाण्डुज्युतितिमिरमशीकेशेषकल्माषमीशा जृम्भोद्भूतेन पिङ्गं सरसिजरजसा सञ्चया सोणसूचिः प्रातः प्रारम्भकाले सकलमपि जगच्चित्रमुन्मीलयन्ति कान्तिस्तीक्ष्णत्विषोक्ष्णां मुदमुपन मुदमुपनयता तूलिके वातुलां वः आयान्ति किं सुमेरोः सरणिररुणिता पाद्मरागैः परागैः राहोऽसि महारजनविरचिता वैजयन्ती रथस्या माजिष्ठी पष्टवाहा वळिविद्युतशिरश्चामराळिनुलोकैः आसिङ्क्यालोकितैवं सवितुरघनुतेस्तात् तत्प्रभावः ध्वान्तध्वंसं विधत्तेन तपति वृचिमन्नातिरूपं व्यनक्ति न्यक्तं नीत्वापि नक्तं न वितरते तरां तावदह्नस्त्विषं यः सप्रातर्वाविरंसीद सकलपटिमा पूरयन्विष्मदासा आशावासावकाशावतरणतरुणप्रक्रमोऽर्कप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणु प्रत्यक्षं यत्परोक्षं यदिह यदपरं न स्वरं शाश्वतं च यः सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारं सवितुरवतुवो बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभवति नीतोद्देशलब्धावकाशं वह्नेद्दार्वादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दो यच्छत्रैलोक्यभूषा विधिरगदहनं राष्ट्रवृष्ट्यासु तद्वो बाहुल्योत्पाद्य कार्याधिकतरमवतादेकमये अर्कते मे वार्कतेजः